ॐ मेधा देवी जुषमाणा न आगाद्विश्वाची भद्रासु मनस्यमाना त्वजाजुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः त्वजाजुष्टऋषिर्भवति देवि त्वजा ब्रह्मागतः श्रीरुतत्वजा त्वजाजुष्टश्चित्रम् विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना बुभावा धत्ताम् पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीम् मेधा सरस्वती सा माम् मेधासुरभिर्जुषताग स्वाहा आमाम् मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सा माम् मेधासु प्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मय्यग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्योऽभ्राजो दधातु ॐ शान्तिः शान्तिः शान्तिः।